श्री महामृत्युंजय कवच श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युंजयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पालान् अमरात्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्पे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्धनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीयं पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसव मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दी पातु कौवेर्यां मेषान्यामीश्वरोऽवतु ईशानः सलिले पायत् घोरः पातु कानने अन्तरिक्षे वामदेवः पायात्ता पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यं मायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतान् मृत्युस्तस्य न विद्यते लिखितं भूर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यशचैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्य कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन। श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पालान् अमरात्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्पे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्धनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीयं पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः
प्रसौ मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दी पातु कौवेर्यां मेषान्यामीश्वरुवतु ईशानः सलिले पायत् घोरः पातु कानने अंतरिक्षे वामदेवः पायात्ता पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यं मायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतान् मृत्युस्तस्य न विद्यते लिखितं भूर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यशचैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्य कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन श्रीदेव्युवाच भगवन् सर्वधर्मज्ञं सृष्टिस्थितिलयात्मकं मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पालान् अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्पे विनियोगः प्रकीर्तितः ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्धनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्युर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीयं पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसौ मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दी पातु कौवेर्यां मेषान्यामीश्वरुवतु ईशानः सलिले पायत् घोरः पातु कानने अंतरिक्षे वामदेवः पायात्ता पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यं मायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतान् मृत्युस्तस्य न विद्यते लिखितं भूर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यशचैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि
नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्य कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन। श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पालान् अमरात्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुदाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्पे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्धनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीयं पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसव मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दी पातु कौवेर्यां मेषान्यामीश्वरोऽवतु ईशानः सलिले पायत् घोरः पातु कानने अन्तरिक्षे वामदेवः पायात्ता पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यं मायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतान् मृत्युस्तस्य न विद्यते लिखितं भूर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यशचैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्य कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन। श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पालान् अमरात्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुदाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्पे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्धनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु
दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीयां पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसौ मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दी पातु कौवेर्यां मेषान्यामीश्वरवतु ईशानः सलिले पायत् घोरः पातु कानने अंतरिक्षे वामदेवः पायात्ता पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदां सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यं मायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतान् मृत्युस्तस्य न विद्यते लिखितं भूर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यशचैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्य कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन श्रीदेव्युवाच भगवन् सर्वधर्मज्ञं सृष्टिस्थितिलयात्मकं मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पालान् अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्पे विनियोगः प्रकीर्तितः ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्धनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीयां पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसौ मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दी पातु कौवेर्यां मेषान्यामीश्वरवतु ईशानः सलिले पायत् घोरः पातु कानने अंतरिक्षे वामदेवः पायात्ता पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदां सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यं मायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतान् मृत्युस्तस्य न विद्यते
लिखितं भूर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यशचैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्य कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन। श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पालान् अमरात्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्पे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्धनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीयं पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसव मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दी पातु कौवेर्यां मेषान्यामीश्वरुवतु ईशानः सलिले पायत् घोरः पातु कानने अन्तरिक्षे वामदेवः पायात्ता पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यं मायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतान् मृत्युस्तस्य न विद्यते लिखितं भूर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यशचैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्य कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन। श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पालान् अमरात्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्पे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे
सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्धनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्युर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीयं पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसौ मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दी पातु कौवेर्यां मेषान्यामीश्वरवतु ईशानः सलिले पायत् घोरः पातु कानने अंतरिक्षे वामदेवः पायात्ता पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यं मायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतान् मृत्युस्तस्य न विद्यते लिखितं भोर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यशचैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्य कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन श्रीदेव्युवाच भगवन् सर्वधर्मज्ञं सृष्टिस्थितिलयात्मकं मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पालान् अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्पे विनियोगः प्रकीर्तितः ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्धनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्युर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीयं पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसौ मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दी पातु कौवेर्यां मेषान्यामीश्वरवतु ईशानः सलिले पायत् घोरः पातु कानने अंतरिक्षे वामदेवः पायात्ता पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं
कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यं मायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतान् मृत्युस्तस्य न विद्यते लिखितं भूर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यशचैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्य कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन। श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पालान् अमरात्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्पे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्धनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीयं पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसव मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दी पातु कौवेर्यां मेषान्यामीश्वरवतु ईशानः सलिले पायत् घोरः पातु कानने अन्तरिक्षे वामदेवः पायात्ता पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यं मायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतान् मृत्युस्तस्य न विद्यते लिखितं भूर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यशचैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्य कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन। श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पालान् अमरात्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतान्
मृत्युंजयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्पे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्धनादूरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीयं पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसव मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दी पातु कौवेर्यां मेषान्यामीश्वरवतु ईशानः सलिले पायत् घोरः पातु कानने अंतरिक्षे वामदेवः पायात्ता पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यं मायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतान् मृत्युस्तस्य न विद्यते लिखितं भूर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यशचैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्य कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन।